इंद्रो ज्येष्ठमनुनक्षत्रमेति यस्मिन् वृत्रं वृत्रधूर्ये तधारा तस्मिन् भयममृधं दुहानाः क्षुधन्दरे मधुरिदान्धुरिष्टिं पुरन्दराय वृषभाय विष्णवे आषाढाय सहमानाय मेरुषे ये इंद्राय ज्येष्ठमधुमज्जुहाना उरङ्गणोदु यजमानाय लोघम् इंद्रो ज्येष्ठमनुनक्षत्रमेति यस्मिन् वृत्रं वृत्रधूर्ये तधारा तस्मिन् भयममृधं दुहानाः क्षुधन्दरे मधुरिदान्धुरिष्टिं पुरन्दराय वृषभाय विष्णवे आषाढाय सहमानाय मेरुषे ये इंद्राय ज्येष्ठमधुमज्जुहाना उरङ्गणोदु यजमानाय लोघम् इंद्रो ज्येष्ठमनुनक्षत्रमेति यस्मिन् वृत्रं वृत्रधूर्ये तधारा तस्मिन् भयममृधं दुहानाः क्षुधन्दरे मधुरिदान्धुरिष्टिं पुरन्दराय वृषभाय विष्णवे आषाढाय सहमानाय मेरुषे ये इंद्राय ज्येष्ठमधुमज्जुहाना उरङ्गणोदु यजमानाय लोघम् इंद्राय स्वाहा ज्येष्ठायै स्वाहा ज्येष्ठाय स्वाहा विजित्यै स्वाहा मम ज्येष्ठनक्षत्रदोषवशात् संभावित समस्तदोषान्नाशय नाशय सकलकार्यानुकूल्यं प्रयच्छ सर्वत्र विजयं प्रयच्छ ज्येष्ठनक्षत्रदेवतायै इंद्राय नमः। ओम शांति शांति शांति।